రథసప్తమి సందర్భంగా మనం చేస్తున్నటువంటి సేవలో భాగంగా ఆదిత్య హృదయాన్ని బ్రహ్మాది దేవతల శ్రీరామస్మృతిని చేసుకున్నాం. श्रीरामाय नमः। ओं रामभद्राय नमः। ओं रामचंद्राय नमः। ओं शाश्वताय नमः। ओं राजीवलोचनाय नमः। ओं जमते नमः। ओं राजेन्द्राय नमः। ओं रघुपुंगवाय नमः। ओं ज्ञानकीवल्लभाय नमः। ओं देवराय नमः। ओं गंगाधराय नमः। ओं जनार्दनाय नमः। ओं विश्वामित्रप्रियाय नमः। ओं कांताय नमः। ओं नमः। ओं त्रिरत्नानुत्तराय रावणी सकृदेव प्रपन्नाय भवास्मीति च याचते अभयं वदामि एतत् व्रतं मम। ओं श्रीरामाय नमः। अतो हि दुर्मना रामः श्रुत्वैवं वदताङ्गिरः सद्यो गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलं वेदवेदान्त वेद्याय मेघश्यामल मूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वा ज्योतिषापतये नमः। सप्तचामीकराभाय वह्नये विश्वे
नाशयत्येष वै भूतं दोषः रहस्तिभिः एष शुक्तेषु एष एव अग्निहोत्रं च फलं चैव अग्निहोत्रिणां वेदाश्च क्रमवश्चैव योगेषु सर्वैष कविः प्रभुः येन मापत्सु वृक्षेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् आवसीदति राघव पूजयस्वैनम् एकाग्रो देवदेवं जगत्पतिं विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च